ॐ श्री परमात्मने नमः। अथ सप्तमोऽध्यायः। अथतः उन्मादनिदानं व्याख्यास्यामः इति स्माह भगवान् आत्रेयः। इह खलु पञ्च उन्मादाः भवन्ति। तद्यथा वात पित्त कफ सन्निपातागन्तुनिमित्ताः तत्र दोषनिमित्ताश्चत्वारः पुरुषाणाम् एवंविधानां क्षिप्रम् अपि निर्वर्तन्ते। तद्यथा भीरूणाम् उपक्लिष्टसत्त्वानाम् उत्सन्नदोषाणां समलविक्रेतोपहितानि अनुचितानि आहारजातानि वैषम्ययुक्तेनोपयोगविधिनोपयुञ्जानानां तन्त्रप्रयोगम् अपि विषमम् आचरताम् अन्याश्च शरीरचेष्टा विषमाः समाचरताम् अत्युपक्षीणदेहानां व्याधिवेगसमुद्भ्रमितानाम् उपहतमनसां वा काम क्रोध लोभ हर्ष भय मोहायासशोकचिन्तोद्वेगादिभिः भूयोऽभिघाताभ्याहतानां वा मनसि उपहते बुद्धौ च प्रचलितायाम् अभ्युदीर्णा दोषाः प्रकुपिता हृदयम् उपसृत्य मनोवहानि श्रोतांसि आवृत्य जनयन्ति उन्मादं पुनः मनो बुद्धि संज्ञा ज्ञान स्मृति भक्ति शील चेष्टाचार विभ्रमं विद्यात्। तस्येमानि पूर्वरूपाणि तद्यथा शिरसः शून्यता चक्षुषोः आकुलता स्वनः कर्णयोः उच्छ्वासस्याधिक्यम् आस्य संश्रवणम् अनन्नाभिलाषा रोचका विपाकाः हृद्ग्रहः ध्यानायाससम्मोहोद्वेगाश्चास्थाने सततं लोमहर्षः ज्वरश्चाभीक्ष्णम् उन्मत्तचित्तत्वम् उदर्दित्वम् अर्दिताकृतिकरणं च व्याधेः स्वप्ने चाभीक्ष्णं दर्शनं भ्रान्तचलितानवस्थितानां रूपाणाम् अप्रशस्तानां च तिलपीडकचक्राधिरोहणं वातकुण्डलिकाभिश्चोन्मथनं निमज्जनं च कलुषाणाम् अम्बसाम् आवर्ते चक्षुषोश्चापसर्पणम् इति। दोषनिमित्तानाम् उन्मादानां पूर्वरूपाणि भवन्ति। ततोऽनन्तरम् एवम् उन्मादाभिनिवृत्तिरेव। तत्र इदम् उन्मादविशेषविज्ञानं भवति। तद्यथा परिसरणम् अजस्रम् अक्षिभ्रुवोष्ठासहन्वग्रहस्तपादाङ्गविक्षेपणम् अकस्मात् सततम् अनियतानां च गिराम् उत्सर्गः फेनागमनम् आस्यात् अभीक्ष्णं स्मितहसितनृत्यगीतवादित्र संप्रयोगाच्चास्थाने वीणा वंश शङ्ख शम्यातालशब्दानुकरणम् असाम्ना यानम् अयानैः अलङ्करणम् अनलङ्कारिकैः द्रव्यैः लोभश्चाभिनिवेशश्च
चाभ्यवहार्येषु अलब्धेषु लब्धेषु चावमानस्तीव्रमात्सर्यं च कार्श्यं पारुष्यम् उत्पिण्डितारुणाक्षता वातोपशय विपर्यासात् अनुपशयता च इति वातोन्मादलिङ्गानि भवन्ति। अमर्षः क्रोधः संरम्भश्चास्थाने शस्त्रलोष्ट्र कषाकाष्ठमुष्टिभिः अभिहननं स्वेषां परेषां वा अभिद्रवणं प्रच्छाय शीतोदकान्नाभिलाषः सन्तापश्चातिवेलं ताम्रहरितहारिद्रसंरब्धाक्षता पित्तोपशय विपर्यासात् अनुपशयता च इति पित्तोन्मादलिङ्गानि भवन्ति। स्थानम् एकदेशे तूष्णीं भावः अल्पशश्चङ्क्रमणं लालासिंहाणकश्रवणम् अनन्नाभिलाषः रहस्कामता बिभत्सत्वं शौचद्वेषः स्वप्ननित्यता स्वयथुरानने शुक्लस्तिमितमलोपदिग्धाक्षत्वं श्लेष्मोपशय विपर्यासात् अनुपशयता च इति श्लेष्मोन्मादलिङ्गानि भवन्ति। त्रिदोषलिङ्गसन्निपाते तु सान्निपातिकं विद्यात् तमसाद्यम् आचक्षते कुशलाः। साध्यानां तु त्रयाणां साधनानि स्नेह स्वेद वमन विरेचनास्थापनानुवासनोपशमन नस्तः कर्म धूम धूपनाञ्जनावपीड प्रदमनाभ्यङ्ग प्रदेह परिषेकानुलेपन वधबन्धनावरोधन वित्रासन विष्मापन विस्मारण पतर्पण शिराव्यजनानि। भोजनविधानं च यथा स्वं युक्त्या यच्चान्यत् अपि किञ्चित् निदानविपरीतम् औषधं कार्यं तदपि स्यात् इति। भवति चात्र उन्मादान् दोषजान् साध्यान् साधयेत् विशत् उत्तमः। अनेन विधियुक्तेन कर्मणा यत् प्रकीर्तितं यस्तु दोषनिमित्तेभ्यः उन्मादेभ्यः समुत्थानपूर्वरूपलिङ्गवेदनोपशय विशेषसमन्वितो भवति उन्मादः तम् आगन्तुकम् आचक्षते। केचित् पुनः पूर्वकृतं कर्मा प्रशस्तम् इच्छन्ति तस्य निमित्तम्। तस्य च हेतुः प्रज्ञापराध एव इति भगवान् पुनर्वसुः आत्रेयः। प्रज्ञापराधात्ययं देवर्षि पितृगन्धर्व यक्ष राक्षस पिशाच गुरुवृद्ध सिद्धाचार्य पूज्यानवमत्याहितानि आचरति। अन्यद्वा किञ्चित् एवं विधं कर्मा प्रशस्तम् आरभते तमात्मना हतम् उपघ्नन्तो देवादयः कुर्वन्ति उन्मत्तम्। तत्र देवादिप्रकोपनिमित्तेन आगन्तुक उन्मादेन पुरस्कृतस्य इमानि पूर्वरूपाणि भवन्ति। तद्यथा देवगो ब्राह्मण तपस्विनां हिंसारुचित्वं कोपनत्वं नृशंसाभिप्रायता अरतिः
ओजो वर्णच्छाया बलवपुषाम् उपतप्तिः स्वप्ने च देवादिभिः अभिभर्त्सनं प्रवर्तनं च इति। ततः अनन्तरम् उन्मादाभिनिर्वृत्तिः। तत्र अयम् उन्मादकराणां भूतानाम् उन्मादयिष्यताम् आरम्भविशेषो भवति। तद्यथा अवलोकयन्तो देवा जनयन्ति उन्मादम्। गुरुवृद्धसिद्धमहर्षयोऽभिसपन्तः पितरो दर्शयन्तः स्पृशन्तो गन्धर्वाः समाविशन्तो यक्षाः राक्षसास्त्वात्मगन्धम् आघ्रापयन्तः पिशाचाः पुनः आरुह्य वाहयन्तः तस्येमानि रूपाणि भवन्ति। तद्यथा अत्यात्मा बलवीर्य पौरुष पराक्रम ग्रहण धारण स्मरण ज्ञानवचन विज्ञानानि अनियतश्चोन्मादकालः उन्मादयिष्यताम् अपि खलु देवर्षि पित्रे गन्धर्व यक्ष राक्षस पिशाचानां गुरुवृद्धसिद्धानां वा एषु अन्तरेषु अभिगमनीयाः पुरुषा भवन्ति। तद्यथा पापस्य कर्मणः समारम्भे पूर्वकृतस्य वा कर्मणः परिणामकाले एकस्य वा शून्यगृहवासे चतुष्पथाधिष्ठाने वा सन्ध्यावेलायाम् अप्रयतभावे वा पर्वसन्धिषु वा मिथुनीभावे रजस्वलाभिगमने वा विगुणे वा ध्ययन बलिमङ्गलहोमप्रयोगे नियमव्रतब्रह्मचर्यभङ्गे वा महाहवे वा देशकुलपुरविनाशे वा महाग्रहोपगमने वा स्त्रिया वा प्रजननकाले विविधभूताशु वा शुचिस्पर्शने वा वमनविरेचनरुधिरस्रावे अशुचेरप्रयतस्य वा चैत्यदेवायतनाभिगमने वा मांस मधु तिल गुड मद्योच्छिष्टे वा दिग्वाससी वा निशिनगर निगम चतुष्पथोपवन श्मशान घातन विगमने वा द्विज गुरु सुरयति पूज्याभिदर्शने वा धर्माख्यान व्यतिक्रमे वा अन्यस्य वा कर्मणो प्रशस्तस्यारम्भे इत्यभिघातकाला व्याख्याता भवन्ति। त्रिविधं तु खलु उन्मादकराणां भूतानाम् उन्मादने प्रयोजनं भवति। तद्यथा हिंसा रतिः अभ्यर्चनं च इति तेषां तं प्रयोजनविशेषम् उन्मत्ताचारविशेषलक्षणैः विद्यात्। तत्र हिंसार्थिनोन्माद्यमानोऽग्निं प्रविशति अप्सु निमज्जति स्थलाच्छ्वभ्रे वा पतति शस्त्रकशाकाष्ठलोष्ट मुष्टिभिः हन्ति आत्मानम् अन्यच्च प्राणवधार्थम् आरभते किञ्चित् तम् असाध्यं विद्यात् साध्यौ पुनर्द्वौ इतरौ तयोः साधनानि मन्त्रौषधिमणिमङ्गलबल्यूपहारहोमनियम व्रतप्रायश्चित्तोपवास स्वस्त्ययन प्रणिपातगमनादीनि एवं एते पञ्चोन्मादा व्याख्याता भवन्ति। ते तु खलु निजागन्तुविशेषेण साध्या साध्यविशेषेण च प्रविभज्यमानाः पञ्चसन्तो द्वावेव भवतः तौ च परस्परम् अनुबध्नीतः कदाचित् यथोक्त हेतु संसर्गात्
तयोः संश्रेष्टम् एव पूर्वरूपं भवति संश्रेष्टम् एव च लिङ्गम् तत्र साध्यसंयोगं साध्यसंयोगं च साध्यं विद्यात् साध्यं तु साध्यसंयोगं तस्य साधनं साधनसंयोगमेव विद्यात् इति भवन्ति चात्र नैव देवा न गन्धर्वा न पिशाचा न राक्षसा न चान्ये स्वयमक्लिष्टम् उपक्लिश्नन्ति मानवम् ये त्वेनम् अनुवर्तन्ते क्लिश्यमाणं स्वकर्मणा न स तद्धेतुकः क्लेशो न यस्ति कृतकृत्यता प्रज्ञापराधात् सम्भूते व्याधौ कर्मज आत्मनः नाभिसंश्चिद् बुधो देवान् न पितॄन्नापि राक्षसान् आत्मानम् एव मन्येत कर्तारं सुखदुःखयोः तस्मात् श्रेयस्करं मार्गं प्रतिपद्येत नोऽत्र सेत् देवादीनाम् अपचितिः हितानां चोपसेवनम् ते च तेभ्यो विरोधश्च सर्वम् आयत्तमात्मनि तत्र श्लोकः संख्यानिमित्तं प्राग्रूपं लक्षणं साध्यता न च उन्मादानां निदानेऽस्मिन् क्रियासूत्रं च भाषितम् इति अग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते निदानस्थाने उन्मादनिदानं नाम सप्तमोऽध्यायः इति श्री धन्वन्तरिः अर्पणम् अस्तु।